हरि ओं नमो नमः सुप्रभातम्। अद्य 50 सर्गः अद्य अनुवर्तयामः अस्माकं पठनम्। तत्र 57 सर्गः इति मन्ये। मङ्गलश्लोकेन आरम्भः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। सुप्रभाता निशा रामपूर्वा संध्या प्रवर्तते। उत्तिष्ठोत्तिष्ठ भद्रं ते गमनायाभिरोचया। कौसल्या सुप्रजा रामपूर्वा संध्या प्रवर्तते। उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामया रमणीयं प्रसन्नाम्बुसन्मनुष्यमनो यथा मा निषादप्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम् न ते वागमृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमाम् स्थास्यन्ति गिरयः यावत् सरितश्च महीतले रामायणकथा तावत् लोकेषु प्रचरिष्यति रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावत् ऊर्ध्वमधश्च मल्लोकेषु निवत्स्यसि सूर्यस्यापि भवेत् सूर्यो हिरण्येरग्निः प्रभोः प्रभुः श्रिया श्रीश्च भवेत् अग्र्या कीर्त्याः कीर्तिः क्षमा क्षमा दैवतं दैवतानां च भूतानां भूतसत्तमः रसकेह्य गुणादेवी वने वाप्यथवा पुरे। अनुवर्तयामः अस्माकं रामायण कथापठनं बालकाण्डे 57 सर्गः। 56 सर्गे तस्मिन् विश्वामित्रेण वसिष्ठस्य उपरि अनेकविधास्त्रक्षेपणम् अस्त्राणि बहूनि दिव्यानि क्षिपति। वसिष्ठेनापि ब्रह्मदण्डेन एकेन ब्रह्मदण्डेन वसिष्ठेनापि कृतं निवारणं करोति तपोबलात् तद् वर्णनं तदानीं ज्ञायते ओहो अस्त्रबलं बाहुबलं राज्यबलं धनबलं एतत् सर्वं नास्ति समानं तपोबलात् इति ज्ञातं भवति। कथा सारांशः वसिष्ठेनापि ब्रह्मदण्डेन एकेन निवारितम् इति कारणात् अथ च ब्रह्मतेजो बलस्य बलीयः तु बलीयस्त्व प्रतिपादनम् अत्यन्तं बलवत्तरम् इति प्रतिपादनम् आसीत्। इदानीं क्रुद्धः भवति विश्वामित्रः कथं पराजितः अहम् इति। पुनश्च महिष्या इत्युक्ते राज्ञी भवति, राज्ञा सह चक्रवर्ती आसीत् किल विश्वामित्र, अतः दक्षिणां दिशं गत्वा तीव्रं तपः तपति। तत्र तपः तेपे ततो
ब्रह्मणः सकाशात् विश्वामित्रस्य राजर्षि पदवी प्राप्तिः भवति। एतस्मिन्नेव काले इक्ष्वाकुकुलजस्य त्रिशङ्कुः नाम्ना तस्य त्रिशङ्कोः मनसि यजनेन अहं स्वशरीरेण स्वर्गं गमिष्यामि इति यागः आरब्धुं कर्तुं सः उद्युक्तः भवति तस्मिन्नेव काले। इति इच्छया वसिष्ठान्तिकम् आगच्छति सः त्रिशङ्कुः। इदम् अशक्यम् इति वसिष्ठेन उक्ते तप्यमानानां वसिष्ठपुत्राणां निकटे त्रिशङ्कोः गमनं भवति। तत् अद्य पठामः। अस्तु। ततः सन्तप्तहृदयः नाम विश्वामित्रः स्मरन् निग्रहमात्मनः विनिश्वस्य कृतवैरहमात्मना वैरः कृतः किल वसिष्ठेन सह स दक्षिणां दिशं गत्वा महिष्या सह राज्ञी भवति राजा भवति राज्ञी भवति राज्ञा सह राघव तताप परमं घोरं विश्वामित्रो महातपस् इति शब्दस्य एकवचनं महातपाः सकारान्तरूपं फलमूलाशनः दान्तः चचार परमं तपः। फलमूलाशनः आहार नियमं पालयति इति अश्नाति इत्युक्ते खादति। आशनः इत्युक्ते फलमूलखादनः एव तस्य फलमूल आहारः एव तस्य फलमूल आहारः सः इत्युक्ते आहार नियमं पाठयति। पुनः दान्तः इत्युक्ते इन्द्रिय निग्रहमपि दममपि पालयति। एवं आहार नियमं पालयति इन्द्रिय निग्रहणं कृत्वा परमं तपः करोति इति अर्थः। तपः कथम् आरब्धं करणीयम् अस्माकमपि बोधः अस्ति अत्र। अतः अस्य जज्ञिरे पुत्राः सत्यधर्मपरायणाः। तत्र तस्य पुत्राः अपि भवन्ति। हविष्पन्दः मधुष्पन्दः दृढनेत्रः महारथः इति भवन्ति तत्र दीर्घकालात्। चत्वारः पुत्रः भवन्ति हविष्यन्दः मधुष्यन्दः दृढनेत्रः महारथः इति चत्वारः भवन्ति। पूर्णे वर्षसहस्रे तु ब्रह्मा लोकपितामहः अब्रवीत्। साक्षात् ब्रह्मा एव प्रत्यक्षं कृत्वा किम् अब्रवीत् वाक्यम् अब्रवीत्। किं वाक्यं विश्वामित्रं तपोधनम् अब्रवीत् जिताः राजर्षिलोकाः उत्तमलोकाः राजर्षिलोकाः जिताः। कथं तपसा जिताः। अत्यन्तम् उत्तम तपः कारणेन उत्तमलोकाः राजर्षिलोकाः जिताः इति वदति। हे कुशिकात्मजा ते इत्युक्ते तव तपसा भवतः तपसा इति अर्थः। अनेन तपसा त्वां हि राजर्षिः इति विद्महे। इतः परं वयं जानीमः भवान् राजर्षिः इति प्रख्याति प्रसिद्धिः भवति। यदि ब्रह्मा भवति चेत् तत्र निश्चयेन प्रसिद्धिः प्रख्यातः भवति तस्य। एवम् उक्त्वा महातेजस् एकवचनं महातेजाः जगाम सह दैवतैः त्रिविष्टपं ब्रह्मलोकं लोकानां परमेश्वरः। पुनः ब्रह्मलोकं दैवलोकं परमेश्वरः लोकानां परमेश्वरः ब्रह्मा पुनः गच्छति तत्र। विश्वामित्रोऽपि तच्छ्रुत्वा क्रिया इत्युक्ते लज्जया किञ्चित् अवाङ्मुखः
सन्तुष्टः भवति विश्वामित्रः। किञ्चित् अवाङ्मुखः दुःखेन महता आविष्टः स्वमन्युः इदम् अब्रवीत्। इत्युक्ते आनन्देन यदा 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 कस्यचित् अत्यन्तं मनसा इच्छा भवति, ईप्सितं भवति, मनसा इष्टं भवति, तत् फलति चेत् दुःखम् आगच्छति किल। अहम् एतावत् प्रयत्नं कृतवान् इति आगच्छति। तदेव अत्र अस्ति। दुःखेन महता आविष्टः स्वमन्युः इदम् अब्रवीत्। कोपमपि आगच्छति तदा। स्वमन्युः इदम् अब्रवीत्। किं वदति? तपश्च सुमहत् तप्तं राजर्षिः इति मां विदुः। इतः परम् अहं राजर्षिः इति चिन्तयति। देवाः सर्षिगणाः सर्वे नास्ति मन्ये तपः फलम्। देवाः सर्षिगणाः सर्वे नास्ति मन्ये तपः फलम्। इदानीं देवाः सर्षिगणाः सर्वे अपि मन्ये नास्ति तपः फलम् इति वदति सः। एवम् एतावत् पर्यन्तं पठितवन्तः इति मन्ये। तर्हि अत्र पश्यन्तु। निश्चित्य मनसा भूय एव महातपः। इत्युक्ते एतावत् तपः कृतवान् अहं, सुमहत् तपं राजर्षिः इति मां विदुः। देवाः सर्षिगणाः सर्वे अपि राजर्षिः इति मां विदुः किल। किं चिन्तयति? तपः फलं नास्ति, इतोपि तपः करोमि इति चिन्तयति। इत्युक्ते नास्ति मन्ये तपः फलं। सम्पूर्णतया यत् इच्छति तत् न प्राप्तम् इति मत्वा एवं निश्चित्य मनसा भूय एव महातपाः तपश्चकार धर्मात्मा। काकुत्स्थः, हे काकुत्स्थः, हे राम, परमात्मवान् विश्वामित्रः। इतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः। इतस्मिन्नेव काले सत्यवादी जितेन्द्रियः त्रिशङ्कुः इति विख्यातः प्रसिद्धः इक्ष्वाकुकुलवर्धनः, तस्य बुद्धिः समुत्पन्ना। यजेयम् इति राघव, यजेयम् इति बुद्धिः समुत्पन्ना भवति। गच्छेयं स्वशरीरेण देवतानां परां गतिं वसिष्ठं स समाहूय कथयति। तस्य बुद्धिः किं भवति समुत्पन्ना? कीदृशी बुद्धिः समुत्पन्ना भवति इत्युक्ते यजेयं, यज्ञः कार्यः मया इति बुद्धिः भवति। तेन किम् उद्दिश्य इत्युक्ते स्वशरीरेण गच्छेयं, स्वर्गलोकं स्वशरीरेण गच्छेयम् इति। देवतानां परां गतिं, तादृश लोकाः भवति, देवलोकम् अस्ति किल, तत्र शरीरेण सह गच्छेयम् इति चिन्ता भवति। तस्य बुद्धिः उत्पन्ना भवति। वसिष्ठं स समाहूय, वसिष्ठं गुरुः अस्ति किल, कुलगुरुः अस्ति, इक्ष्वाकुवंशगुरुः अस्ति। समाहूय तस्य तम् आहूय कथयामास, कथयति, चिन्तितं यत् वसिष्ठः किं वदति? वसिष्ठेन महात्मना किम् उक्तम्? अशक्यम् इति च उक्तः। सः उक्तः, कः सः? इक्ष्वाकुकुलवर्धनः त्रिशङ्कुः वसिष्ठेन उक्तः। किम्? अशक्यम्, एतत् न शक्यते इति वदति। स्वशरीरेण देवलोकं गमनम् अशक्यम् इति वदति। नाम रिजेक्ट् यत् इच्छति कर्तुं तत्र रिजेक्शन् भवति।
तदेव प्रत्याख्यातः। प्रत्याख्यास्यति इत्युक्ते तत् न शक्यं, न कर्तुं शक्यते इति, तदेव प्रत्याख्यातः सः। प्रत्याख्यातः त्रिशङ्कुः वसिष्ठेन, सः किं करोति? राजा अस्ति किल, बहु तेषां निश्चयः भवति किल, निश्चयात्मकं भवति, व्यवसायः भवति किल, अतः अन्वेषणं करोति, कथम् एतत् अहं सम्पादयामि, कथम् एतत् अहं प्राप्नोमि इति दक्षिणां दिशं गच्छति। ततः तत् कर्मसिद्ध्यर्थं पुत्रान् तस्य गतो नृपः। वसिष्ठस्य पुत्रान् प्रति गच्छति त्रिशङ्कुः। शतपुत्राः सन्ति इति मन्ये वसिष्ठस्य। पुत्रान् ततः गतः नृपः। वासिष्ठाः, वसिष्ठस्य पुत्राः वासिष्ठाः। दीर्घतपस्तपः यत्र हि तेपिरे, यत्र ते दीर्घतपं तपस् ते कुर्वन्ति तत्र गच्छति। त्रिशङ्कुः तु महातेजाः शतं परमभास्वरं वसिष्ठपुत्रान्, कति वसिष्ठपुत्रान् अत्र अस्ति? शतं वसिष्ठपुत्रान् परमभास्वरं परमदीप्तयुक्तं ददृशे, नाम तत्र पश्यति। तप्यमानान्, तपः तीव्रतपं तप्यमानान् मनस्विनः, उत्तमाः ते। सो अभिगम्य, उत्तमशीलाः इति मनस्विनः। सो अभिगम्य सः, नाम त्रिशङ्कुः अभिगच्छति, तान् शतपुत्रान् प्रति, वासिष्ठान् प्रति अभिगच्छति। महात्मानः सर्वानेव गुरोः सुतान्, तान् सर्वान् गुरोः सुतान् अभिगम्य अभिवाद्य, अभिवादनं कृत्वा आनुपूर्वेण, यथा न्यायं यथा क्रमः इति अर्थः। आनुपूर्वेण इत्युक्ते ह्रिया किञ्चित् अवाङ्मुतः, विनयं, ह्रिया इत्युक्ते लज्जा, अवाङ्मुखः किञ्चित् मुखं नम्य विनम्य किञ्चित् अवाङ्मुखः अब्रवीत् सः। महात्मानः सर्वानेव कृताञ्जलिः, शरणं वः प्रपन्नोऽहं, शरण्यात् शरणं गतः। प्रत्याख्यातः हि भद्रं वो वसिष्ठेन महात्मना, यष्टु कामः महायज्ञं तदनुज्ञातुमर्हत। अहं प्रत्याख्यातः, भद्रं वः, युष्माकं मङ्गलं भवतु इति मधुरवचनेन वसिष्ठेन महात्मना अहं प्रत्याख्यातः, कार्यं कर्तुम् इच्छामि, यष्टु कामः, यष्टुं कर्तुं मम इच्छा अस्ति, महायज्ञं तदनुज्ञातुम् अर्हसि, अनुजानन्तु, अनुज्ञां कुर्वन्तु इति वदति। गुरुपुत्रान् अहं सर्वान् नमस्कृत्य प्रसादये, अहं प्रसादयितुम् इच्छामि भवतः सर्वान् इति वदति। शिरसा प्रणतः याचे ब्राह्मणान् तपसि स्थितान्, ते मां भवन्तः सिद्ध्यर्थं याजयन्तु समाहिताः इति प्रार्थयति। किं सशरीरः यथा अहं देवलोकम् अवाप्नुयां, शरीरेण सह, सशरीरः इत्युक्ते अहं शरीरेण सह कथं देवलोकं प्राप्नोमि तथा कुर्वन्तु इति प्रार्थयति। सिद्ध्यर्थं, तत् कार्यसिद्ध्यर्थं प्रार्थयति। प्रत्याख्यातः वसिष्ठेन गतिम् अन्यां तपोधनाः गुरुपुत्रान् ऋते सर्वान् नाहं पश्यामि काञ्चन। अन्यः कश्चित् अस्ति इति अहं न पश्यामि इति वदति। इक्ष्वाकुणां हि सर्वेषां पुरोधाः परमा गतिः। गतिः, अन्या गतिः अस्ति वा? काचित्, काचन अन्या गतिः अस्ति वा इत्युक्ते काञ्चन अन्यां गतिं
कांचन अन्यां गतिं नाहं पश्यामि इति वदति। यदा अहं प्रत्याख्यातः वसिष्ठेन तदा का मम गतिः इति चिन्तयन् भवतां सर्वेषां समीपम् आगतवान् इति वदति। गुरुपुत्रान् ऋते, ऋते इत्युक्ते भवतां सर्वेषां विहाय अन्यः कश्चित् अस्ति वा इत्युक्ते अहं न जानामि, गतिम् अन्यां न पश्यामि अहम् अज्ञात्वा काञ्चन, अतः भवतां समीपम् आगतवान् इति वदति। इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः। यदा यदा इक्ष्वाकु वंशकुले यत् यत् राजा इच्छति तत्र तत्र पुरोधः इत्युक्ते पुरोहितः, कुलपुरोहितः एव परमागतिः भवति किल। यदि सः एव न करोति कार्यं तर्हि मम का गतिः इति अर्थः अस्ति अत्र। इक्ष्वाकूणां हि सर्वेषां पुरोधाः पुरोहितः परमागतिः तस्मात् अनन्तरं सर्वे भवन्तः दैवतं मम। तस्य अनन्तरं यदि तत्र कार्यं न भवति, सः एव अल्टिमेट् किल, ततः अपि न कार्यं भवति चेत् भवन्तः एव कार्यं कर्तुं समर्थाः इति वदति। ते बहु क्रुद्धाः भवन्ति ते सर्वे। किमर्थम् इत्युक्ते अस्माकं गौरवं पितुः वसिष्ठस्य गौरवं न कृतवान् भवान् इति ते क्रुद्धाः भवन्ति इदानीं। तत् 58 सर्गे भवति। ततः त्रिशङ्कोः वचनं श्रुत्वा क्रोधसमन्वितं ऋषिपुत्रशतं राम राजानमिदमब्रवीत् प्रत्याख्यातोऽसि दुर्मेधः गुरुणा सत्यवादिना तं कथं समतिक्रम्य शाकान्तरम् उपेयिवान्। त्रिशङ्कोः वचनं श्रुत्वा क्रोधसमन्वितं ऋषिपुत्रशतं हे राम राजानम् इदम् अब्रवीत्। इदं किम् अब्रवीत्? क्रोधसमन्वितम् अब्रवीत्। भवान् प्रत्याख्यातः, पूर्वं त्वं प्रत्याख्यातः असि हे दुर्मेधः गुरुणा सत्यवादिना। सत्यपालकः सः वसिष्ठः सत्यवादी, तेन सत्यवादिना प्रत्याख्यातः। तं कथं समतिक्रम्य इत्युक्ते गुरुवचनं समतिक्रम्य इत्युक्ते आदरणं न कृत्वा, निरादरणं कृत्वा पुनः अन्यां शाखाम् इत्युक्ते पुनः अन्यां शाखां कथं भवान् प्राप्नोति इति वदति। इत्युक्ते अन्यमार्गं, तत्र मार्गः नास्ति इति सत्यवादी वदति, अस्माकं पिता वदति। तत्र आदरः अस्ति वा नास्ति वा भवतः इति कोपम् आगच्छति। कथं भवान् अन्यमार्गम् अन्यशाखाम् इत्युक्ते अन्यमार्गं कथं अवलम्ब्य वृक्षम् आरोहति इति अर्थः अस्ति। कथं भवान् एतत् पुनः पुनः कर्तुम् इच्छति इति कोपम् आगच्छति। इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमागतिः इति वदति। न च अतिक्रमितुं शक्यं वचनं सत्यवादिनः। सर्वदा इक्ष्वाकूणां कुले पुरोहित एव परमागतिः किल। यत्र सः वदति तत् अल्टिमेट् वर्ड् इति एते वदन्ति सर्वे। परमागतिः, पूर्वं सः किं वदति? परमागतिः कथं मम अन्यः मार्गः इति सः चिन्तयति। एते वदन्ति परमागतिः इत्युक्ते अन्यमार्गः मा मार्गं मा चिन्तयतु तथा इति वदति। न च अतिक्रमितुं शक्यं वचनं सत्यवादिनः। तस्य वचनम् अतिक्रमितुं न शक्यम् इति वदन्ति। अशक्यम् इति सोवाच वसिष्ठः भगवान् ऋषिः तं वयं वै समाहर्तुं क्रतुं शक्ताः कथञ्चन। कथं वयं तत् कर्तुं शक्नुमः यत् भगवान् वसिष्ठः पूर्वमेव उक्तवान् अशक्यम् इति ते वदन्ति। कथञ्चन कथं शक्ताः इति।
बालिशः त्वम् इदानीं दुर्वचनमस्ति। बालिशः इत्युक्ते स्टूपिड् इति अर्थः। इत्युक्ते तत्र बाल इव व्यवहारं करोति इति अर्थः। ज्येष्ठ इव व्यवहारं न करोति। नरश्रेष्ठ गम्यतां स्वपुरं पुनः याजने भगवान् शक्तः त्रैलोक्यस्यापि पार्थिवा। याजने भगवान् शक्तः त्रैलोक्यस्यापि पार्थिवा। अवमानं कथं कर्तुं तस्य शिक्षामहे वयम्। याजने भगवान् शक्तः त्रैलोक्यस्यापि पार्थिवा। अवमानं कथं कर्तुं तस्य शिक्षामहे वयम् इति वदति। यदि वयं कुर्मः इदानीं तदानीं तु अवमानः भवति किल वसिष्ठस्य। सः न इति उक्तवान्, वयं सर्वे कृतवन्तः इत्युक्ते अवमानं भवति इति अपि कोपम् आगच्छति। याजने भगवान् शक्तः इत्युक्ते वसिष्ठः भगवान् इत्युक्ते तस्य पितुः, तेषाम् आदरणं तथा भवति पुत्राणाम्। अतः याजने त्रैलोक्यस्यापि पार्थिवः शक्तः, तदर्थम् अवमानं कथं कर्तुं तस्य शिक्षामहे वयं। तेषां तद्वचनं श्रुत्वा क्रोधपर्याकुलाक्षरं, ते सर्वे अपि कोपेन वदन्ति किल एतत् सर्वं। ततः वचनं सर्वं क्रोधपर्याकुलाक्षरम् इति अस्ति। स राजा पुनरेव एतान् इदं वचनम् अब्रवीत्। पुनः एतत् वचनं वदति। प्रत्याख्यातः भगवता, पुनः गुरुपुत्रैः अपि प्रत्याख्यातः इति वदति। तथैव हि गुरुपुत्रैः अहं प्रत्याख्यातः इति वदति। इत्युक्ते पुनः रिजेक्शन् कार्यस्य पुनः गतिः नास्ति मम इति चिन्तयति। तदेव चिन्तयति सः। अन्यां गतिं गमिष्यामि इति वदति। इदानीम् अहम् अन्यां मार्गम् अन्वेषणं करोमि इति वदति। स्वस्ति वः अस्तु, भवतां सर्वेषां मङ्गलमस्तु, तपोधनाः इति वदति। इत्युक्ते पुनः ते किं चिन्तयन्ति, प्रथमं वसिष्ठस्य अवमानं कृतवान्, इदानीम् अस्माकं सर्वेषामपि अवमानं कृतवान् इति चिन्तयन्ति ते सर्वे। ऋषिपुत्रास्तु तच्छ्रुत्वा वाक्यं घोर अभिसंहितं घोर अभिसंहितम् इत्युक्ते घोरयुक्तं। कथं पुनः निरादरणं करोति, आदरः एव नास्ति तस्य इति कोपम् इतोपि अधिकम् आगच्छति। शापं ते शापवचनं वदन्ति ते। शेपुः इत्युक्ते शापं कुर्वन्ति। परमसंक्रुद्धाः किं वदन्ति शापं, ते सर्वे अपि परमसंक्रुद्धाः, परम् अत्यन्तं क्रुद्धाः, कोपं गत्वा चण्डालत्वं गमिष्यसि इति शापं ददति। चण्डालः भवतु इति शापम्। इत्युक्त्वा ते महात्मानः विविशुः स्वं समाश्रमं, पुनः आश्रमं प्रविशन्ति। अथ रात्र्यां व्यतीतायां राजा चण्डालतां गतः। रात्रि अनन्तरं राजा चण्डालतां प्राप्नोति। चण्डाल रूपं सर्वं तथा। नीलवस्त्रधरः, नीलः, परुषः, आकारमपि परुषं भवति। ध्वस्तमूर्धजः, केश इत्यादिकमपि सम्यक् न भवति। ध्वस्त इत्युक्ते अस्तव्यस्तं भवति। मूर्धजः इत्युक्ते केशः, मूर्धजः इत्युक्ते केशाः सर्वे अपि। यदा चण्डालः शुचिः न भवति किल, चण्डालस्य केश शुचिः अपि न भवति। एवं ध्वस्तः केशाः भवन्ति इति तस्य वस्त्राणि अपि सुन्दराणि न भवन्ति। नीलवस्त्रधरः, नीलः, परुषः अपि भवति, मधुरं न भवति, आकारमपि वचनमपि न भवति, तथा त्रिशङ्कु भवति। चित्यमाल्याङ्गरागश्च, चित्यमाल्याङ्गरागश्च इत्युक्ते तादृशवर्णः, माल्य अङ्गरागः, अङ्गवर्णमपि चित्यमाल्यैव मलिनमिव भवति इति अस्ति। आयसाभरणो भवत्, सुवर्णाभरणं राज्ञां भवति किल, आयसाभरणं भवति चण्डालानाम् इति अत्र अस्ति।
तं दृष्ट्वा मन्त्रिणः सर्वे, इदानीं पूर्वं तस्य मन्त्रिणः राज राज राजानम् अनुगच्छन्ति इति एते सर्वे अपि तं दृष्ट्वा मन्त्रिणः सर्वे भीतं प्राप्नुवन्ति, त्यजन्ति अपि। त्यज्य चण्डालरूपिणं प्राद्रवन्, ततः धावन्ति भयात्। प्राद्रवन् सहिता राम पौराः, ये अस्य अनुगामिनः, पूर्वं पौराः मन्त्रिणः अनुगच्छन्ति किल, ते सर्वे अपि इदानीं द्रवन्ति ततः। एको हि राजा काकुत्स्थ जगाम परमात्मवान्, एषः एको हि परमात्मवान् दह्यमानः दिवारात्रं विश्वामित्रं तपोधनं गच्छति। एषः जगाम इत्युक्ते गच्छति स्म। विश्वामित्रस्तु तं दृष्ट्वा राजानं विफलीकृतं, विफलीकृतं नाम प्रत्याख्यातम् इति, विफलीकृतं चण्डालरूपं, चण्डालरूपमपि विफलीकृतं। राम प्रथमं तु कार्यफलं यत् चिन्तयति तत् विफलं भवति, कार्यस्य तत् विफलीकृतं, पुनः चण्डालरूपिणं शापमपि प्राप्नोति इति मुनिः विश्वामित्रः कारुण्यम् आगतः, तस्य किञ्चित् करुणा भवति विश्वामित्रस्य। कारुण्यात् सः महातेजा विश्वामित्रः वाक्यं परमधार्मिकः वदति। किं वदति? इदं जगाद, इदं वदति वाक्यं। गदति इत्युक्ते वदति। भद्रं ते राजानं घोरदर्शनम् इति वदति। राजा एव इदानीं घोरदर्शनः इति भद्रं ते इति वदति। राजानं घोरदर्शनं किम् आगमनकार्यं ते राजपुत्र महाबला, आगमनस्य कार्यं किम् इति वदति। अयोध्याधिपते वीर शापात् चण्डालतां गतः इति जानाति। अथ तद् वाक्यम् आकर्ण्य राजा, इदानीं सः वदति, राजा वदति अयोध्यादि, अथ तद् वाक्यम् आकर्ण्य राजा चण्डालतां गतः इति वाक्यम् अब्रवीत्। प्राञ्जलिः वाक्यं वाक्यज्ञः वाक्यकोविदं प्रत्याख्यातः अस्मि इति वदति। इदानीं त्रिशङ्कुः केन प्रत्याख्यातः अस्मि? गुरुणा वसिष्ठेन, पुनः गुरुपुत्रैः अपि तथैव अहं प्रत्याख्यातः अस्मि। अनवाप्य एव तं कामं मया प्राप्तः विपर्ययः। तं कामम् इत्युक्ते तं यज्ञं यत् यष्टुमिष्टवान् तत् अनवाप्य एव मया किं प्राप्तम् इत्युक्ते विपर्ययः प्राप्तः। विपर्ययः इत्युक्ते एतादृश चण्डालरूपम् एतत् सर्वं प्राप्तवान् अहम् इति वदति। किं तत् मम इष्टं, किं यज्ञं यत् भवती कर्तुम् इष्टवान् इत्युक्ते सशरीरः दिवं यायाम् इत्युक्ते सशरीरः स्वशरीरेण दिवं गच्छेयं। यायाम् इत्युक्ते गच्छेयं। कथं? तथा मे सौम्यदर्शन, हे विश्वामित्र, हे सौम्यदर्शन इति वदति। किमर्थम् इत्युक्ते इदानीं क्रोधः नास्ति इति कारणात् सौम्यदर्शनः। परन्तु एषः क्रोधः आगच्छति चेत् दहति एव सर्वं। मया च इष्टं क्रतुशतं, पूर्वं मया कृतं, क्रतुशतम् अपि कृतं मया पूर्वं। यज्ञशतं, क्रतुः इत्युक्ते यज्ञः, तच्च न अवाप्यते फलं, तथापि कथं न अवाप्नोमि फलम्। अनृतं नोक्तपूर्वम्, असत्यं कदापि न उक्तवान्। न च वक्ष्ये कदाचन, भविष्यत्काले अपि कदापि असत्यं न वदामि। अतः अहं योग्यः अस्मि इति वदति। राजा अपि अस्मि,
बहूनि क्रतूनि अहं कृतवान् पूर्वं, यज्ञाः अपि कृताः मया, एवं वदति। कृच्छ्रेषु अपि इत्युक्ते कष्टेषु अपि गतः सौम्य क्षत्रधर्मेण ते शपे इति वदति। यज्ञैः बहुविधैः इष्टं प्रजा धर्मेण पालिताः। एतत् क्षत्रधर्मं किल, राजधर्मम् एतत् सर्वं। तत् बहु कष्टेषु अपि अहं कृतवान् एतत् सर्वम् इति वदति। गुरवः च महात्मानः शीलवृत्तेन तोषिताः। उत्तमवृत्तिः मम, उत्तम शीलं मम, शीलवृत्तेन गुरवः अपि बहवः इत्युक्ते दानधर्मादिकम् इत्यादि कृत्वा तान् सर्वान् अपि अहं सन्तोषं यथा ते प्राप्नुवन्ति तथा कृतवान् पूर्वम्। एतत् सर्वम् अहं कृतवान्, तथापि किमर्थं मम यज्ञं सफलं न भवति इति तस्य प्रश्नः भवति। धर्मे प्रयतमानस्य, सर्वदा धर्मे एव प्रयत्नं मम भवति किल। यज्ञं च आहर्तुम् इच्छतः, यज्ञम् आहर्तुम् इत्युक्ते कर्तुं, समापयितुं, यज्ञं कर्तुम् इच्छतः मम, इच्छन्नस्मि मम इच्छतः परितोषं न गच्छन्ति गुरवः मुनिपुङ्गवा। मम गुरवः एतत् विषये परितोषं न गच्छन्ति, ते तेषां प्रसादनं कर्तुम् अहम् अशक्तवान् इति सत्यं वदति विश्वामित्रं। हे मुनिपुङ्गव इति वदति। दैवमेव परं मन्ये पौरुषं तु निरर्थकम्। एतावत् प्रयत्नं कृतवान् अहं, पौरुषं निरर्थकं वा इति पृच्छति। अहं मन्ये राजा किं करोति, सर्वदा पौरुषेण कार्यं करोति किल। इदानीं पौरुषेण यदा यदा कार्यं न सम्भवति तदा तदा मनुष्यः किं वदति, हो हो पौरुषेण सर्वं निरर्थकं वा इति चिन्तयति किल। अहं मन्ये दैवमेव परं मन्ये इति आश्चर्येण वदति। अहो आश्चर्यं, पौरुषं निरर्थकं वा इति वदति। दैवेन आक्रम्यते सर्वं, दैवं हि परमा गतिः इति मन्ये इति वदति। तस्य मे परमार्थस्य प्रसादम् अभिकाङ्क्षतः कर्तुमर्हसि भद्रं ते दैवोपहत कर्मणः। भवान् दैवं यत्र अनुकूलं न भवति तत्रापि दैव उपहत कर्मणः कर्म अपि भवान् करोति। इत्युक्ते भवान् यत्र यत्र दैवमेव परं भवति तत्र भवान् पौरुषकारेण तपोबलेन भवान् तदपि तादृश कष्टकर्माणि अपि भवान् करोति इति प्रशंसां कृत्वा विश्वामित्रं प्रसादयितुं, तस्य प्रसादं प्राप्तुं सः प्रयत्नं करोति त्रिशङ्कुः। परमार्थस्य इत्युक्ते परमदुःखितः सः। न अन्यां गतिं गमिष्यामि इति वदति। भवानेव शरणम् इति वदति, शरण्यं। न अन्यां गतिं गमिष्यामि, न अन्यत् शरणम् अस्ति मे इति वदति। त्वमेव शरणम् इति वदति। न अन्यत् शरणम् अस्ति मे, दैवं पुरुषकारेण निवर्तयितुम् अर्हसि इति वदति। अत्र एव मुख्यं पदमस्ति एतत्। कदाचित् दैवम् अनुकूलं न भवति, तदा पौरुषेण पुरुषकारेण तत् निवर्तयितुम् इत्युक्ते परिवर्तयितुं, यत् यत् अनुकूलं न भवति तत् कथम् अनुकूलं वयं साधयामः इति पुरुषकारेण इति अर्थः। तत् सामान्यकार्यं नास्ति किल तत्। अतः एव त्रिशङ्कोः कथा बहु प्रसिद्धा कथा अस्ति एतत्। इत्युक्ते यत्र यत्र दैवस्य विधिः भवति,
विधिमुत्सृज्य पुरुषकारेण कथं ते कुर्वन्ति इति आश्चर्यं। कथं ते चिन्तयन्ति तत्र। सर्वे वयं किं कुर्मः, लिमिटेशन् यत् भवति तत्रैव वयं स्थास्यामः किल। लिमिटेशन् अपि ते तीर्त्वा, इत्युक्ते बियाण्ड् लिमिटेशन्स् ते चिन्तयन्ति तथा। उक्तवाक्यं तु राजानं कृपया कुशिकात्मजः, कृपया उक्तवाक्यं श्रुत्वा कुशिकात्मजः अब्रवीत्, मधुरं वाक्यम् अब्रवीत्। किं वदति, साक्षात् चण्डालतां गतम् इक्ष्वाको स्वागतं वत्स, जानामि त्वां सुधार्मिकम्। अहं जानामि धर्मपालने भवान् सर्वदा प्रयत्नं करोति। स्वागतं, शरणं ते प्रदास्यामि, भवतः शरणं ददामि अहम् इति वदति। शरणं पृष्टवान् किल, अहं शरणं प्रदास्यामि, मा भैषीः, भयं नास्ति तव इति वदति। हे नृपपुङ्गव, हे नृपश्रेष्ठ, इदानीं भयं मास्तु, मम समीपे आगतवान्, चिन्ता मास्तु इति वदति। अहम् आमन्त्रये सर्वान् महर्षीन् पुण्यकर्मणः, ये महर्षयः पुण्यकर्मणः भवन्ति तान् सर्वान् अहम् आहूय, इत्युक्ते आमन्त्र्य, यज्ञसाह्यकरान्, यज्ञविषये साहाय्यं ते करिष्यन्ति इति वदति। राजन् ततः यक्ष्यसि निर्वृतः इति वदति। पुनः तत् कार्यं भवान् करोति। निर्वृतः इत्युक्ते तत् करोति इति अर्थः। यक्ष्यसि तथा पुनः करोति इति अर्थः। गुरुशापकृतं रूपं यदिदं त्वयि वर्तते, इदानीं गुरुशापकृतं चण्डालरूपं भवति किल, यदिदं त्वयि वर्तते अनेन सह रूपेण, एतेन रूपेण एव सशरीरः एव स्वर्गलोकं प्रति गमिष्यसि भवान् इति वदति। इदानीं भवान् चिन्ता मा करोतु, कार्यं वयं कुर्मः इति धैर्यवचनं वदति विश्वामित्रः। हस्तप्राप्तम् अहं मन्ये स्वर्गं तव नराधिपा। अहं चिन्तयामि इदानीं यत् कार्यं बहु कष्टम् अस्ति इति भवान् पूर्वं चिन्तितवान्, इदानीं तत् हस्ते प्राप्तम्, इत्युक्ते बहु समीपम् अस्ति तत् फलं, कार्यसिद्धिः फलम्। अतः एव हस्तप्राप्तम् इत्युक्ते इदमिदानीमेव वयं प्राप्नुमः शीघ्रमेव इति अर्थः अस्ति। हस्तप्राप्तम् अहं मन्ये स्वर्गं तव नराधिपा। यः त्वं कौशिकम् इत्युक्ते विश्वामित्रम् आगम्य शरण्यं शरणागतः, भवान् किं कृतवान्, विश्वामित्रं प्रति आगत्य शरण्यं पृष्ट्वा शरणागतः भवान्, अतः इदानीं कार्यं कुर्मः वयम् इति धैर्यवचनं वदति। एवमुक्त्वा महातेजाः पुत्रान् परमधार्मिकान् आदेशं करोति। पुत्रान् सर्वान् विश्वामित्रः व्यादिदेश आज्ञापयति। महाप्राज्ञान् यज्ञसंभार कारणात्, यज्ञसंभार कारणमस्ति, तत्र कार्यं भवति किल, अतः सर्वान् आह्वयति। सर्वान् शिष्यान् अपि आहूय वाक्यमेतत् उवाचः। सर्वान् ऋषीन् स वासिष्ठान् आनयध्वं मम आज्ञया सर्वान् ऋषीन् आनयन्तु। स शिष्यान् सुहृदश्चैव सर्तुजः, इत्युक्ते ऋत्विजनाः अपि सुबहुश्रुतान्, ये विद्या संपन्नान् सर्वे, सुबहुश्रुतान् इत्युक्ते विद्या संपन्नान्, यत् अन्यः वचनं ब्रूयात्, इत्युक्ते केचन विपरीतं वचनं यदि वदन्ति तत् मह्यं निवेदयन्तु इति अपि वदति अत्र। यद् अन्यः वचनं ब्रूयात् मद्वाक्य बलचोदितः
तत् सर्वम् अखिलेन उक्तं मम आख्येयम् इत्युक्ते पुनः मां मह्यं निवेदयन्तु। अनादृतं, यत्र अनादृतम् इत्युक्ते अनादरणवचनम्। आदृतम् इत्युक्ते आदरणं, भक्ति, श्रद्धा यत्र भवति। अनादृतम् इत्युक्ते श्रद्धाविरहितवचनं, भक्तिविरहितवचनं, विपरीतवचनं, विरुद्धवचनं, विपर्ययवचनं यत्र यत्र भवन्तः शृण्वन्ति तत् तत् मह्यं निवेदयतु इति वदति। तस्य तद्वचनं श्रुत्वा दिशो जग्मुः तदाज्ञया, तस्य आज्ञया दिशः गच्छन्ति। आजग्मुः अथ दिशेभ्यः सर्वेभ्यः इत्युक्ते सुबहुश्रुतान् विद्यासम्पन्नान् ऋषीन् सर्वान् आनयन्ति किल। अतः कथं बलम् अधिकं भवति अस्माकम् इत्युक्ते सर्वान् तत्र दिशः दिशेभ्यः सर्वेभ्यः ब्रह्मवादिनः तत्र आगच्छन्ति। ते च शिष्याः समागम्य मुनिं ज्वलिततेजसं ज्वलिततेजाः सकारान्त ज्वलिततेजाः विश्वामित्र, द्वितीय विभक्ति विश्वामित्रं ज्वलिततेजसम् ऊचुश्च वचनं सर्वं सर्वेषां ब्रह्मवादिनाम्। ऊचुश्च वचनं सर्वं सर्वेषां ब्रह्मवादिनां। श्रुत्वा ते वचनं, ते वदन्ति वचनं सर्वेषां ब्रह्मवादिनां। श्रुत्वा सर्वं वचनं श्रुत्वा ते सर्वे समायान्ति द्विजातयः। एतत् सर्वम् आह्वानं ते श्रुत्वा समायान्ति, तत्र आगच्छन्ति। सर्वदेशेषु च आगच्छन् वर्जयित्वा महोदयं सर्वदेशेषु च आगच्छन्। आगच्छन् नाम तत्र आगतवन्तः। वर्जयित्वा महोदयम् इत्युक्ते वसिष्ठः न आगच्छति इति अर्थः। वसिष्ठस्य विहाय वर्जयित्वा महोदयं सर्वे आगच्छन्ति। वासिष्ठं यच्छतं सर्वं यत् शतं, यत् प्लस् शतं यत् शतं, यत् शतं सर्वं वासिष्ठम् इत्युक्ते शतपुत्राः अपि तत्र न आगच्छन्ति। ते सर्वे अपि क्रोधपर्याकुलाक्षरं वदन्ति, क्रोधेन वदन्ति। इदानीं तत् पूर्वं वदति किल विश्वामित्र, यत् कोपेन यत् किं किं वदन्ति, यः यः वदति तत् सर्वं मह्यं निवेदनीयम् इति वदति किल। इदानीं यथा आह एते सर्वे शतपुत्राः वासिष्ठाः यथा वदन्ति, यथा आह आहुः वचनं सर्वं शृणु त्वं मुनिपुङ्गव इति ते वदन्ति। किं वदन्ति वासिष्ठाः वसिष्ठपुत्राः इति अत्र ते वदन्ति, शृणु तत् सर्वं त्वं मुनिपुङ्गव इति वदति। किं चेत् याजकः सर्वदा ब्राह्मणः भवति किल, पुनः यजमानः अपि तत्र क्षत्रियः राजा भवति किल। अत्र विरुद्धमस्ति यज्ञम् इति ते वदन्ति। याजकः ब्राह्मणः अस्ति वा यथा वसिष्ठः? न, विश्वामित्रः तु क्षत्रियः इति वदन्ति ते। क्षत्रियः याजकः यस्य यज्ञस्य क्षत्रियः याजकः भवति, पुनः तत्र यजमानः राजा अस्ति वा इति चेत् चण्डालस्य विशेषतः इति वदन्ति। इत्युक्ते यस्य यज्ञस्य याजकः क्षत्रियः, यस्य यज्ञस्य यजमानः चण्डालः, तत्र कथम् एतत् साधयन्ति भवन्तः इति क्रोधवचनं ते वदन्ति। बहु परुषमस्ति एतत्, निष्ठुरवचनम् इति वदन्ति एतादृशवचनं। क्षत्रियो याजकः यस्य चण्डालस्य विशेषतः कथं सदसि भोक्तारः हविः तस्य सुरर्षयः। यज्ञसमापनसमये
देवाः सर्वे अपि आगत्य भोक्तारः भवन्ति किल, यज्ञभुजः भवन्ति किल ते सर्वे अपि। अतः एतादृशस्थले यत्र क्षत्रियः याजकः भवति, यस्य चण्डालस्य विशेषतः यज्ञः भवति, तत्र कथम् आगच्छन्ति देवाः सर्वे इति परुषं निष्ठुरवचनं ते वदन्ति। स्पष्टं किल। ततः ब्राह्मणाः वा महात्मानः भुक्त्वा चण्डालभोजनं चण्डालेन निर्मितं सर्वं कार्यं तत्र भवति। ब्राह्मणा वा महात्मानो वा भुक्त्वा चण्डालभोजनं कथं स्वर्गं गमिष्यन्ति, ते अपि यत्र यत्र सर्वे अपि आगतवन्तः, ते अपि कथं स्वर्ग उत्तमलोकप्राप्ति कथम् एतत् सर्वम् इति ते वदन्ति। विश्वामित्रेण पालिताः, विशिष्य विश्वामित्रेण पालिताः सर्वे अपि महात्मानः ब्राह्मणाः अपि कथम् उत्तमलोकः प्राप्नुवन्ति। एतत् वचन नैष्ठुर्यम्, नैष्ठुर्यम् इत्युक्ते अति घोरं, नैष्ठुर्यं श्रोतुमपि हार्ष् इति अर्थः। एतत् वचनं नैष्ठुर्यम् ऊचुः संरक्तलोचनाः। संरक्तलोचनाः इत्युक्ते नेत्रं सर्वं रक्तवर्णं भवति यदा यदा ते वदन्ति एतत् सर्वम्, इत्युक्ते कोपेन वदन्ति एतत् सर्वं। वासिष्ठाः मुनिशार्दूला सर्वे समहोदयाः, महोदयेन सह वसिष्ठेन सह वासिष्ठाः एवम् उक्तवन्तः इति वदन्ति। तेषां तद्वचनं श्रुत्वा सर्वेषां मुनिपुङ्गवः, विश्वामित्रः तत्सर्वं श्रुत्वा एषः अपि क्रोधसंरक्तनयनः, क्रोधेन नयनं रक्तवर्णं भवति। भवन्तः पश्यन्ति वा न पश्यन्ति वा अहं न जानामि। यदा यदा कश्चित् अत्यन्तं क्रोधं भवति, तस्य नेत्रद्वयमपि सम्यक् रक्तवर्णं भवति। तदेव क्रोधसंरक्तनयनः विश्वामित्रः स रोषमिदम् अब्रवीत्। रोषेण झटिति एवं वदति। किं वदति? कोपेन रोषेण किं वदति? यद् दूषयन्ति, इदानीं दूषणं कुर्वन्ति किल, यद् दूषयन्ति माम् अदुष्टम् अहं दोषरहितः इति वदति। स्वयम् अदुष्टं मां तपः उग्रं समास्थितं, मया उग्रं तपः समास्थितं पूर्वम्, अहम् अदुष्टः अस्मि, कथं माम् अदुष्टं दूषयन्ति एते इति रोषेण वदति। भस्मीभूताः दुरात्मानः भविष्यन्ति न संशयः इति वदति। इति सर्वे भस्मीभूताः भवन्ति पुत्राः इति। अद्यते कालपाशेन नीता वैवस्वतक्षयम्, इति सर्वे अपि मरणं प्राप्नुवन्ति, भस्मीकृताः भवन्ति, शतपुत्राः इति क्रोधेन वदति विश्वामित्रः। सप्त जातिशतानि एव मृतपाः सम्भवन्तु ते। सप्त जातिशतानि एवं मृतपाः इत्युक्ते मृतजन्तूनां भोजनमेव येषां लो लैफ् इति भवन्ति किल जन्तूनां, तादृश ते सम्भावनं भवतु इत्युक्ते चण्डालस्य अपि हीनाः किल तत् तादृशम् एवं वदति। श्वमांसनियताहाराः इत्युक्ते श्वशुनकमांसमपि खादनं कुर्वन्ति, चण्डालरूपं तदेव। मुष्टिकाः नाम निर्घृणाः, पुनः निर्घृणाः इत्युक्ते तत्र दया एव न भवति, क्रौर्येण एतादृश शुनकमांसम् इत्यादि मृतशरीरस्य खादनम् इत्यादि तत्र तत् कृत्वा दया अपि किमर्थं किमपि दया न भवति। तादृश घोरं यथा ते जीवनं प्राप्नुवन्ति तथा ते भवन्तु इति विश्वामित्रः वदति। क्रोधेन तत् सर्वं वदति सः।
अत्र अत्र मुष्टिका इति जातिः अस्ति, नीचजातिः अस्ति मुष्टिका इति। तदेव च भवति। यथा मुष्टिका इति नीचजातिः, तत्र किमपि दया किमपि न भवति, घृणा किमपि न भवति। पुनः विकृतरूपं ते प्राप्य विरूपाश्च रूपमपि घोररूपं प्राप्य लोकान् अनुचरन्तु इमान्, इमान् लोकान् अनुचरन्तु चरन्ति इति। महोदयश्च दुर्बुद्धिः माम् अदूष्यं हि अदूषयत्। महोदयश्च इत्युक्ते वसिष्ठः अपि दुर्बुद्धिः एव माम् अदूष्यम्, अहं दूषणं न अर्हम्। अदूष्यम् इत्युक्ते मम दोषरहितमपि कथम् एतत् कृतवान् इति एवं वदति। एवं सर्वं विश्वामित्रः दूषयति इति अर्थः। अदूषयत् विश्वामित्रः, दूषितः सर्वलोकेषु निषादत्वं गमिष्यति इति वदति। इदानीं दूषितः सः वसिष्ठः निषादत्वं गमिष्यति इति वदति। प्राण अतिपातनिरतः निरनुक्रोशतां गतः इति अपि वदति। पुनः प्राण अतिपातनिरतः इति अपि वदति पुनः। इत्युक्ते अतिपात इत्युक्ते प्राण हर्तुम् इत्युक्ते हननं कर्तुम् इति अर्थः। प्राण अतिपात इत्युक्ते प्राणान् हर्तुं, हरति किल। अतिपात इत्युक्ते मारयति। निषादत्वम् इत्युक्ते किं? हंटर् किल। सः किं करोति? प्राणान् हरति किल। तत्र दया किमपि न भवति, मारयति एव सर्वान्। एवं तस्मिन्नेव कार्ये निषादत्वं किं भवति? तस्मिन्नेव कार्ये निरतः भवन्ति। इत्युक्ते हननकार्ये एव तेषां जीवनं भवति, अन्यत् किमपि कार्यं न भवति इति। निरनुक्रोशताम्, अनुक्रोश इत्युक्ते दयाभावं, करुणाभावं। तत् अनुक्रोशतां भवति वा इत्युक्ते निरनुक्रोशतां गच्छन्ति। इत्युक्ते किमपि तत्र कारुण्यं न भवति, करुणारहितः प्राणान्, जन्तुप्राणान्, सर्वेषां प्राणान् अपि हरति। यथा निषादत्वं तथा ते गमिष्यन्ति इति विश्वामित्रः वदति। दीर्घकालं मम क्रोधात् दुर्गतिं वर्तयिष्यति। मम क्रोधकारणात् दीर्घकालं दुर्गतिं वर्तिष्यति। एवं एतत् सर्वं दुर्गतिः किल, तदेव गमिष्यति। एतावत् उक्त्वा वचनं विश्वामित्रः महातपाः विरराम। यावत् कोपं भवति तावत् वचनं भवति। एतावत् उक्त्वा वचनं, कोपं किं करोति? एतादृशवचनम् आगच्छति। विश्वामित्रः महातपाः विरराम, तदानीं विरमति। महातेजा ऋषिमध्ये महामुनिः। अग्रे 6तमः सर्गः। तपोबलहतान् ज्ञात्वा वसिष्ठान् समहोदयान्। इदानीं तपोबल हत इत्युक्ते विहीनं, हीनं भवति किल। ज्ञात्वा वसिष्ठान् सममहोदयान् इत्युक्ते वसिष्ठः वासिष्ठाः पुत्राः, शतपुत्राः अपि सर्वे अपि, सर्वान् कथं ज्ञात्वा? तपोबलहीनम् इति ज्ञात्वा ऋषिमध्ये महातेजाः विश्वामित्रः अभ्यभाषत। किं वदति ऋषिमध्ये विश्वामित्रः? अयम् इक्ष्वाकुदायादः, अयम् इक्ष्वाकुदायादः इति वदति। इत्युक्ते इक्ष्वाकुवंशे जननं प्राप्तवान्। इक्ष्वाकुवंशदायादः त्रिशङ्कुः इति प्रसिद्धः
इत्युक्ते विश्रुतः। धर्मिष्ठः च, धर्मिष्ठः अपि इत्युक्ते धर्मात्मा अपि। वदान्यश्च इत्युक्ते दानम् अतीव दानं कृत्वा उत्तमशीलवृत्तिः यस्य भवति सः वदान्यः इति भवति। वदान्यश्च धर्मिष्ठश्च मां शरणं गतः, मां चैव एषः शरणं गतः। स्वेन अनेन शरीरेण देवलोकं गच्छामि इति इच्छा भवति। गच्छामि इति इच्छा एव जिगीषा इति भवति। यथा मोक्तुम् इच्छा मुमुक्षा, भोक्तुम् इच्छा बुभुक्षा, गन्तुम् इच्छा जिगीषा। गन्तुम् इच्छया इत्युक्ते जिगीषया। देवलोकं जिगीषया, देवलोकं गन्तुम् इच्छया। यथा अयम् इत्युक्ते त्रिशङ्कुः स्वशरीरेण देवलोकं गमिष्यति, यथा तथा गमिष्यति तथा प्रवर्त्यतां, तथा यज्ञः प्रवर्त्यतां, तथा यज्ञस्य प्रवर्तनं भवतु इति भवद्भिः च मया सह, भवद्भिश्च मया सह यज्ञः इदानीं करणीयः इति वदति। प्रवर्त्यतां यज्ञः, आरभ्यताम् इति अर्थः, कार्यम्। विश्वामित्र वच श्रुत्वा सर्वे एव महर्षयः ऊचुः समेताः सहसा धर्मज्ञाः धर्मसंहितं किं वदन्ति, धर्मसंहितं वदन्ति। ऊचुः नाम वदन्ति। समेताः इत्युक्ते तत्र मिलिताः सर्वे। सहसा इत्युक्ते झटिति, यदा सः वदति सहसा किं वदन्ति, अयं कुशिकदायदः मुनिः इत्युक्ते कुशिकवंशे जननं प्राप्तवान् विश्वामित्रः। अयं विश्वामित्रः मुनिः परमकोपनः अत्यन्तं कोपमावि। यत् आह वचनं सम्यक् एतत् कार्यं न संशयः, अस्माभिः तथैव कार्यं। किमर्थम्? एषः मुनिः परमकोपनः अस्ति, यत् यत् वदति तत् तत् वयं कुर्मः इति ते वदन्ति। सम्यक् एतत् कार्यं न संशयः, अग्निकल्पः, भगवान् शापं दास्यति रोषतः। यदि वयम् एतत् कार्यं न कुर्मः तर्हि भगवान् विश्वामित्रः शापं दास्यति कोपतः, रोषतः, रोषेण इति ते भीतिं प्राप्नुवन्तः। तस्मात् प्रवर्त्यतां यज्ञः, तस्मात् यज्ञम् आरभ्यताम् इति ते महर्षयः तत्र वदन्ति, सर्वे महर्षयः। सशरीरः यथा दिवि, दिवि नाम देवलोके, सशरीरे यथा दिवि गच्छेत् इक्ष्वाकुदायादः, इक्ष्वाकु कुले जातः, सः यथा गच्छेत् विश्वामित्रस्य तेजसा इत्युक्ते विश्वामित्रस्य बलेन, तपोबलेन, ततः प्रवर्त्यतां यज्ञः सर्वे समधितिष्ठता, सर्वे अपि सिद्धाः भवन्ति। एवमुक्त्वा महर्षयः सञ्जरुः ताः क्रियाः तदा, तथा सम्यक् ते आहरन्ति। ताः क्रियाः ते समारभन्ते इति अर्थः। यत् यत् यज्ञक्रियाः भवन्ति, याजकश्च महातेजा विश्वामित्रो अभवत् क्रतौ यज्ञे। क्रतुः इत्युक्ते यज्ञः, क्रतौ इत्युक्ते यज्ञे। कः याजकः? विश्वामित्रः एव याजकः। महातेजा विश्वामित्रः याजकः। यद्यपि एषः तपोबलकारणात् याजकः, तथापि वासिष्ठाः किं वदन्ति, यत्र याजकः क्षत्रियः तत्र यज्ञः कथं सम्पूर्णं भवति इति ते वदन्ति। परन्तु अत्र एषः एव याजकः भवति। ऋत्विजः च आनुपूर्वेण मन्त्रवत् मन्त्रकोविदाः। ऋत्विजः
अपि यज्ञकार्ये ये तत्र भवन्ति आनुपूर्वेण इत्युक्ते यथा क्रमं यथा विधि यथा शास्त्रम् इति क्रमशः भवन्ति किल। आनुपूर्वेण इत्युक्ते प्रथम सोपानं किं, द्वितीयसोपानं किं, तृतीयकार्यं किं, चतुर्थकार्यं किं, तत् ते सर्वं जानन्ति। अतः एव मन्त्रकोविदः मन्त्रवित् अपि मन्त्रवत् मन्त्रकोविदः ज्ञानं तेषां भवति। प्रथममन्त्रं किं, द्वितीयमन्त्रं किम् इति किं वक्तव्यं ते सर्वं जानन्ति। चक्रुः इत्युक्ते कुर्वन्ति स्म, अकुर्वन् सर्वाणि कर्माणि ते कुर्वन्ति स्म इति। यथा कल्पं यथा विधि, यथा शास्त्रं कल्पितं यथा कल्पं यथा विधि यथा शास्त्रं क्रमशः इति। आनुपूर्वेण यथा कल्पं यथा विधि एतत् सर्वं समानार्थकम्। कल्पम् इत्युक्ते तत्र प्रथमकल्पः द्वितीयकल्पः इति सोपानानि भवन्ति। यथा विधि तत्र कालेन महता विश्वामित्रः महातपाः चकार आवाहनं तत्र भागार्थं सर्वदेवताः। एवं महता कालेन यज्ञसमापनं तत् सर्वं कृत्वा यथा विधि यथा कल्पं तत् सर्वं कृत्वा विश्वामित्रः महातपाः आवाहनं करोति भागार्थम्। इदानीं यज्ञ यत् यत् समर्पणं भवति, देवानां समर्पणं भवति, तत्र भागं भोक्तुं देवाः आगच्छन्ति यज्ञस्य अन्तिमसमये। तादृशसमयम् आगच्छति यज्ञकार्ये। आवाहनसमये भागं तत्र भवति यत् देवताः भुञ्जन्ते भोक्तुम् आगच्छन्ति। सर्वदेवताः भागार्थम् आवाहनं करोति सः। परन्तु किं भवति, देवताः तत्र आगच्छन्ति वा इत्युक्ते न अभ्यागमन् तदा तत्र भागार्थं सर्वदेवताः इत्युक्ते एतावत् कार्यं कृत्वा सर्वदेवताः भागार्थं यज्ञभागार्थं भोक्तुं तत्र न अभ्यागमन् न आगतवन्तः। ततः कोपसमाविष्टः विश्वामित्रः महामुनिः विश्वामित्रः एतावत् कार्यं कृत्वा देवताः न आगच्छन्ति भागार्थं। यदि आगच्छन्ति भागार्थं ततः फलं भवति, यज्ञसिद्धिः समाप्तं भवति, सः स्वर्गं गच्छति। एवं एतत् श्लोक इदानीं सः किं करोति, होमसाधनं भवति, स्रुवम् इति होमसाधनं भवति। तत् होमसाधनम् उद्यम्य इत्युक्ते उपरि कृत्वा इति अर्थः। एकक्षणम्। अस्तु, तर्हि किं भवत्, अत्र सर्वाणि कर्माणि कुर्वन्ति किल मन्त्रकोविदाः यथा कल्पं कल्पः कल्पे यत् उक्तं पुनः यथा विधि शास्त्रे यत् उक्तं तथा महता कालेन कृत्वा स्रुवम् उद्यम्य इत्युक्ते यज्ञसाधनं तत् भवति, तदेव यत् हस्ते भवति तदेव उद्यम्य इत्युक्ते उपरि आकाशे हस्तम् एवं प्रसार्य
क्रोधेन स क्रोधः त्रिशङ्कुम् इदम् अब्रवीत्। इदानीं त्रिशङ्कुम् एतत् वचनं वदति विश्वामित्रः। किं वदति? पश्य मे तपसः वीर्यम् इति वदति। मम तपोबलं पश्यतु इति वदति। स्वार्जितस्य नरेश्वर, स्वेन आर्जितम् एतत् सर्वं तपोबलं पश्यतु हे नरेश्वर, हे त्रिशङ्को इति वदति। एष त्वां सशरीरेण नयामि स्वर्गम् ओजसा। यदि यज्ञेन न संभवति, मम एव बलात्, ओजसा इत्युक्ते बलात्, मम एव स्वबलेन भवन्तं त्वां सशरीरेण स्वर्गं नयामि अहम् इति कोपेन वदति। दुष्प्रापं स्वशरीरेण स्वर्गं गच्छ नरेश्वर। स्वशरीरेण स्वशरीरेण स्वर्गं प्राप्तुम् अति दुष्करं, सामान्य कार्यं नास्ति तत्, दुष्प्रापमेव तत्। तथापि भवान् स्वशरीरेण स्वर्गं गच्छतु, इदानीं चिन्ता मा करोतु इति वदति। किमर्थम् इत्युक्ते स्वार्जितं किञ्चिदपि अस्ति चेत्, मया तपसः बलं वा तपसः फलं वा किमपि अस्ति चेत्, राजन् त्वं तेजसा तस्य सशरीरः दिवं व्रज। सशरीरः इत्युक्ते शरीरेण सह दिवं गच्छतु। उक्तवाक्ये मुनौ तस्मिन् सशरीरः नरेश्वरः दिवं जगाम काकुत्स्थ मुनीनां पश्यतां तदा। आश्चर्यं किं चेत्, तेन बलेन सः उपरि उपरि गच्छति, सः सशरीरेण शरीरेण सह गच्छति। त्रिशङ्कुः दिवं जगाम, दिवं गच्छति। हे राम, हे काकुत्स्थ, कथा अत्र। मुनीनां पश्यतां, सर्वे अपि पश्यन्ति, एषः उपरि उपरि स्वर्गलोकं गतं दृष्ट्वा त्रिशङ्कुम्। इदानीं यदा यदा उपरि उपरि गच्छति त्रिशङ्कुः शरीरेण सह, स्वर्गलोकं गतं दृष्ट्वा त्रिशङ्कुं पाकशासनः इन्द्रः आश्चर्यं प्राप्नोति। सः सर्वैः सुरगणैः देवगणैः सह सर्वैः इदं वचनम् अब्रवीत्। एतत् वचनं वदति, त्रिशङ्को गच्छ भूयः त्वं, गच्छतु इतः, भूयः इतः गच्छतु इति वदति। इत्युक्ते भूयः भूलोकं गच्छतु इति वदति। नासि स्वर्गकृतालयः, भवान् न असि इत्युक्ते त्वम् अत्र स्वर्गकृतालयः न, भवान् स्वर्गकृतालयः न इति वदति। तादृश भवतः तादृश समर्थः न इति वदति। गुरुशापहतः मूढ पथ भूमिम् इति वदति। अवाक्षिराः, गुरुशापेन हतः भवति भवान्, त्वं मूढः अपि, त्रिशङ्कुन् वदति। अतः पुनः पततु, भूमिं पततु इति वदति। कथं पततु भूमौ इत्युक्ते अवाक्षिराः, शिरः अधः भूत्वा साक्षात् भूलोकं भवान् पततु इति वदति। इदानीं शिरः उपरि अस्ति किल, उपरि उपरि गच्छति किल, इदानीं सः किं करोति, भवान् इदानीं अवाक्षिरः भवतु, शिरः अधः भूत्वा पुनः भूलोकं पततु इति वदति इन्द्रः। भूलोके विश्वामित्रः वदति उपरि उपरि गच्छतु इति वदति। इन्द्रलोकात् इन्द्रः किं वदति, अधः पततु मूढ गुरुशापहतः इति इन्द्रः वदति। एवम् उक्तः महेन्द्रेण त्रिशङ्कुः अपततु पुनः, पुनः अधः अधः पतन् अस्ति सः त्रिशङ्कुः। विक्रोशमानः, इदानीं किं करोति, उच्चैः क्रोशं करोति किल त्रिशङ्कुः, अहमित् इदानीं कुत्र गच्छामि इति क्रोशं
करोति। विक्रोशमानः। किं विक्रोशमानः? अतीव उच्चस्वरेण यत् वदति सः एव क्रोशं किल। किं विक्रोशति इत्युक्ते त्राहि मां रक्षतु कृपया, कः मां रक्षति इति। त्राहि इत्युक्ते रक्षतु, अवैहि त्राहि अवतु। विक्रोशमानः त्राहि इति विश्वामित्रं तपोधनं। तस्य शरणं विश्वामित्रः एव किल। अतः विश्वामित्रं वदति कृपया मां रक्षतु इति। तच्छ्रुत्वा वचनं तस्य क्रोशमानस्य त्रिशङ्कोः वचनं श्रुत्वा कौशिकः इत्युक्ते विश्वामित्रः रोषमाहरयत्। पुनः इतोपि तीव्रं रोषम् आगच्छति तस्य। यदा यदा कार्यसिद्धिः न भवति तदा तदा रोषम् अधिकम् अधिकं भवति विश्वामित्रस्य। तिष्ठ तिष्ठ इति वदति। तिष्ठ तिष्ठ इत्युक्ते अस्माकं हिंदी भाषायां ठहरो ठहरो एतत् सर्वं कोलाहलसमये युद्धसमये ते वदन्ति, वीराः वदन्ति, क्षत्रियाः अपि वदन्ति, तिष्ठ तिष्ठ इति वदन्ति। भवतां स्वमातृभाषायामपि एतत् भवति एव। कोलाहलसमये युद्धसमये ते तिष्ठ तिष्ठ आगच्छामि अहं, मम आयुधं स्वीकृत्य आगच्छामि, मारयामि, तिष्ठ तिष्ठ इति वदन्ति। तथा एव तस्य आश्चर्यं तत्। चिन्ता मास्तु, भवान् एकक्षणं तिष्ठतु इति तथा च अब्रवीत्। ऋषि मध्ये स तेजस्वी प्रजापतिः इव अपरः। इदानीं सः कथं भवति विश्वामित्रः? यथा ब्रह्मा स्रष्टा सृजति किल, प्रजापतिः अपि भूतानि सृजति किल, यथा अपरः प्रजापतिः इव, यथा अपरः सृष्टिकर्ता भवति तथा रोषं प्राप्नोति विश्वामित्रः। ऋषि मध्ये तेजस्वी प्रजापतिः इव अपरः सृजन् दक्षिणमार्गस्थान् सप्तर्षीन् अपरान् पुनः। पुनः किं करोति? पुनः सृष्टिं करोति सः विश्वामित्रः। दक्षिणमार्गे सप्तर्षीन् तत्र न सृष्टिं कृतवन्तः पूर्वं प्रजापतेः अपि। इदानीं सः नूतनं सृष्टिं करोति, सृजति। सृजन् दक्षिणमार्गस्थान् सप्तर्षीन् परान् पुनः अपरान् सप्तर्षीन् सृजति। नक्षत्रवंशम् अपरमपि सृजति विश्वामित्रः। आश्चर्यं पश्यतु विश्वामित्रस्य। पुनः नक्षत्रवंशमपि सृजति सः। क्रोधमूर्छितः, क्रोधेन पुनः सृष्टिं करोति। दक्षिणां दिशमास्ताय ऋषि मध्ये महायशाः सृष्ट्वा नक्षत्रवंशं च क्रोधेन कलुषीकृतः। एवं क्रोधेन सह तथा भवति, तथा सृष्टिं करोति एषः। एवं नक्षत्रवंशमपि सृष्ट्वा पुनः अपरम् इन्द्रमपि सृष्टिं करोमि इति चिन्तयति। यदि सः इन्द्रः सहायं न करोति, अपरम् इन्द्रम् अहं सृष्टिं करोमि इति तादृश एवं क्रोधेन कालुष्यं प्राप्नोति एव, कलुषीकृतः। अन्यमन्यं सृष्टति सः, कलुषीकृतः सः क्रोधेन। सः विश्वामित्रः एव। कथं कलुषीकृतः इत्युक्ते क्रोधेन। अन्यमिन्द्रं करिष्यामि इति वदति। लोकः वा स्याद् अनिन्द्रकः, नो चेत् नूतनलोकम् अनिन्द्रकः पुनः भविष्यति इति, तथा सृष्टिं करोमि इति चिन्तयति। दैवतानि अपि सः क्रोधात् स्रष्टुं समुपचक्रमे। पुनः तत्र देवगणान् पुनः तत्र सृष्टिं करोमि इति सः चिन्तयति। एवं देवासुराः अपि तत्र भयं प्राप्नुवन्ति किञ्चित् इदानीं। तदेव अत्र
अग्रे अस्ति। अत्र पश्यन्तु कथं देवासुराः अपि अत्यन्तं सम्भ्रान्ताः। ते वदन्ति विश्वामित्रं, किं वदन्ति अग्रे पश्यन्तु। ततः परमसम्भ्रान्ताः सर्षिसङ्गाः सुरासुराः विश्वामित्रं महात्मानं ऊचुः वदन्ति। सानुनयं वचः इत्युक्ते अनुनयम् इत्युक्ते यथा सान्त्वनम् इत्युक्ते क्रोधेन न वदन्ति इति अर्थः। यथा नयन्ति कार्यनयने कार्यसिद्ध्यर्थं ते कथं वदन्ति पश्यन्तु। अयं राजा महाभागा, हे महाभाग विश्वामित्र, अयं राजा त्रिशङ्कुः गुरुशाप परीक्षतः। क्षतः इत्युक्ते तत्र विद्धः इत्युक्ते शापेन क्षिप्तः, क्षतः इत्युक्ते ताडितः इति अर्थः। क्षतः इति शापेन ताडितः, परिताडितः गुरुशापात्। सशरीरः दिवं यातुं कथम् अर्हति? न अर्हति एव इति वदन्ति। न अर्हति एव तपोधना दिवं यातुं गन्तुं, यातुम् इत्युक्ते गन्तुं। सशरीरः दिवं गन्तुम् अर्हति वा? न अर्हति एव तपोधना इति सानुनयं वचः वदन्ति। इत्युक्ते किमर्थम् एतत् सर्वं करोति? तेषां तद्वचनं श्रुत्वा देवानां मुनिपुङ्गवः अब्रवीत् सुमहत् वाक्यं कौशिकः सर्वदेवताः। सर्वान् देवतान् उद्दिश्य किं वदति अग्रे पश्यन्तु। सशरीरं स्वर्गं प्रापयामि इति प्रतिज्ञां कृतवान् किल इति सः अग्रे वदति। कथम् अहं मम प्रतिज्ञाम् असत्यं करोमि इति अग्रे वदति। पश्यतु। तेषां तद्वचनं श्रुत्वा देवानां मुनिपुङ्गवः अब्रवीत् सुमहत् वाक्यं कौशिकः सर्वदेवताः सशरीरस्य भद्रं वः मङ्गलं भवतु हे देवाः। त्रिशङ्कोः अस्य सशरीरस्य भूपतेः आरोहणं प्रतिज्ञातम्। मया प्रतिज्ञा कृता। कथम् अहम् इदानीम् अनृतं कर्तुम् उत्सहे? अनृतम् इत्युक्ते असत्यं। न अनृतं तत् वाक्यं, मम वाक्यं पुनः न असत्यं कर्तुं शक्नोमि, न कर्तुम् उत्सहे। तथा कर्तुम् अहं न कथम् अहं करोमि इति वदति। एवं वदति सः। उक्त्वा किं वदति अग्रे? त्रिशङ्कुः सशरीरं शाश्वतं वा अथवा निवासं वा, नो चेत् सः सृष्टिं कृतवान् किल, नक्षत्राणि लोकं, यावत् पर्यन्तं नक्षत्रं तत् लोकं सः सृष्टिं कृतवान् तावत् पर्यन्तं तत्र सः तिष्ठतु इति भवन्तः एव अनुमतिं ददतु इति वदति। अग्रे पश्यन्तु। स्वर्गो अस्तु सशरीरस्य। भवन्तः किं कुर्वन्तु? सशरीरे सः यथा स्वर्गं गच्छति, स्वर्गलोकं गच्छति, तथा कुर्वन्तु। त्रिशङ्कोः अस्य शाश्वतः स्वर्गः अस्तु शाश्वतः। अथवा नक्षत्राणि सर्वाणि मामकानि, यथा अहं सृष्टिं कृतवान् तानि सर्वाणि ध्रुवाणि कुर्वन्तु। इत्युक्ते तत्रैव तानि सर्वाणि नक्षत्राणि सर्वाणि तत्रैव यथा तिष्ठन्ति तथा करोन्तु। यावल्लोकाः धरिष्यन्ति तिष्ठन्ति एतानि सर्वशः। यत् मया सृष्टं यत् तत्सर्वं यावत् देवलोकाः अन्ये लोकाः धरिष्यन्ति तावत् पर्यन्तं एतानि अपि तत्र यत् कृतानि तत् सर्वं सुराः सर्वे तत् अनुज्ञातुम् अर्हता इति वदति।
यदि त्रिशङ्कुः स्वर्गलोकं गच्छतु नो चेत् यत् यत् मया सृष्टिं कृतवान् तत्र सर्वं तत्र तिष्ठतु इति वदति सः। एतत् वा करोतु एतत् वा कुर्वन्तु, भवन्तः किम् इच्छन्ति इति वदति इदानीं विश्वामित्रः। अग्रे ते किं वदन्ति पश्यन्तु। हे मुनिश्रेष्ठ, यथा भवान् वदति तथैव भवतु इति एव वदन्ति ते। इत्युक्ते नक्षत्राणि अपि सृष्टिं कृतवान्, ज्योतिश्चक्रं सर्वं। इदानीं त्रिशङ्कुः नक्षत्राणां मध्ये प्रकाशते सः। कथं प्रकाशते इत्युक्ते शिरः अधः पतित्वा तत्र सः आकाशे भवति त्रिशङ्कुः। तत् अग्रे वदति पश्यन्तु। एवमुक्ताः सुराः सर्वे प्रत्युचुः मुनिपुङ्गवम् एवं भवतु अस्तु एवं भवतु इति वदति। भद्रं ते तिष्ठन्तु एतानि सर्वशः, यत् यत् भवान् सृष्टिं कृतवान् तत् तत् सर्वं तिष्ठन्तु एतानि सर्वशः इति वदन्ति। इत्युक्ते ते अपि न अङ्गीकुर्वन्ति स्वर्गलोकं यत् भवान् सृष्टिं कृतवान् तत् अस्तु तथैव तिष्ठन्तु इति वदन्ति देवाः अपि। गगने तानि अनेकानि वैश्वानरपथात् बहिः, वैश्वानरपथात् बहिः नक्षत्राणि मुनिश्रेष्ठ तेषु ज्योतिषु जाज्वलन् अवाक्षिरा त्रिशङ्कुः च, अवाक्षिराः त्रिशङ्कुः च जाज्वलन् तत्र देदीप्यमानः तिष्ठतु अमरसन्निभः। यथा देवसदृशः देवलोके यथा देवाः तिष्ठन्ति तथैव सः तत्रैव तिष्ठतु इति वदति। अनुयास्यन्ति चैतानि ज्योतिंषि, अग्रे किं वदन्ति पश्यन्तु। कीर्तिमान् भवतु सः इति चरितार्थः, कीर्तिमान् भवतु नक्षत्र एतत् इति वदति। अनुयास्यन्ति चैतानि ज्योतिंषि नृपसत्तमं कृतार्थं कीर्तिमन्तं च स्वर्गलोकगतं यथा, यथा स्वर्गलोकगतकीर्तिः भवति जनस्य तथैव त्रिशङ्कोः अपि कीर्तिः तथैव शाश्वतं कीर्तिः भवतु इति ते अग्रीमेण्ट् भवति इदानीं देवानां मध्ये विश्वामित्रं मध्ये। इत्युक्ते तादृश तपोबलं विश्वामित्रस्य इति। अग्रे वदन्तु, अग्रे पश्यन्तु। स्तुतिं कुर्वन्ति, एवं विश्वामित्रस्य स्तुतिं कुर्वन्ति ते सर्वे। विश्वामित्रस्तु धर्मात्मा सर्वदेवैः अभिष्टुतः, अभिष्टुतः इत्युक्ते सर्वे अपि विश्वामित्रं स्तुतिं कुर्वन्ति। ऋषि मध्ये महातेजा बाढमिति एव वदति, बाढम् इति वदति, अङ्गीकारं वचनं वदति। देवताः अपि अङ्गीकारं वचनं वदन्ति। ततो देवाः महात्मानः ऋषयश्च तपोधनाः जग्मुर्यथागतं सर्वे यज्ञस्य अन्ते नरोत्तमा। एवं यज्ञसमापनं भवति। त्रिशङ्कोः कीर्तिः अपि भवति, विश्वामित्रस्य अपि कीर्तिः भवति, पुनः देवानाम् अपि स्वर्गलोक अप्राप्तिः अपि यथा तथा भवति इति एवमस्ति कथा। त्रिशङ्कोः बहु प्रसिद्धं कथा अस्ति। एवं 60तमः सर्गः मङ्गलश्लोकः। अग्रे 61तमः सर्गः अग्रिमवर्गे पश्यामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरि ओं, नमो नमः। धन्यवादः। धन्यवादः महोदय। इंटरेस्टिंग। नमो नमः।